CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 49-100। 14 पाठः। माधवस्य प्रियम् अङ्गम्। अस्मिन् पृष्ठे चित्राणि सन्ति। प्रथमे चित्रे एकः बालकः पर्यङ्के शयनं करोति। सः निद्रामग्नः अस्ति। स्वप्नं च पश्यति। स्वप्ने च स्वकीयान् शरीराङ्गान् पश्यति। माधव नामकः एकः बालकः आसीत्। सः स्वप्ने स्वशरीरस्य अङ्गानि दृष्टवान्। तानि परस्परं चर्चां कुर्वन्ति स्म। पादः वदति, अहं श्रेष्ठः। मम कारणेन माधवः चलति। पादस्य चित्रमस्ति। अपरं चित्रं हस्तस्य वर्तते। हस्तः अनुक्षणं वदति, अरे अरे, मम कारणेन माधवः लिखति, गृहकार्यं करोति, वस्तूनि आनयति च, अतः अहम् एव श्रेष्ठः। नेत्रस्य चित्रं मां विना माधवः किमपि द्रष्टुं शक्नोति किम् इति नयनं वदति। कर्णस्य चित्रं कर्णः स्मितं कृत्वा कथयति, माधवः यदा मार्गे गच्छति तदा पृष्ठतः यानानां ध्वनिं यदि न शृणोति, सावधानः च न भवति, तर्हि दुर्घटना भवेत्। माधवः मम कारणेन एव शिक्षकस्य उपदेशं श्रुत्वा ज्ञानं वर्धयति। सङ्गीतं श्रुत्वा आनन्दं च अनुभवति। पृष्ठसङ्ख्या 15-100। पृष्ठसङ्ख्या 500-100। मुखस्य चित्रं झटिति मुखं सूचयति, भोः सर्वे शृण्वन्तु। माधवः मम कारणेन भोजनं करोति, भाषणं करोति, शिक्षकस्य प्रश्नस्य उत्तरं वदति, मम साहाय्येन उदरमपि भोजनं प्राप्नोति। भवन्तः सर्वे सबलाः भवन्ति, अतः अहम् एव श्रेष्ठः। उदरस्य चित्रम् उदरं सूचयति, भवतु भवतु, कोलाहलं न कुर्वन्तु, वयं सर्वे माधवम् एव पृच्छाम, कः श्रेष्ठः इति। अपरस्मिन् चित्रे माधवः एकैकशः शरीराङ्गैः सह वार्तालापं करोति, तेषां पृथक् पृथक् महत्त्वं च बोधयति। माधवः विचारयति, बोधयति च। मम शरीरस्य सर्वाणि अङ्गानि मम कृते उपकारकाणि सन्ति। अहं नयनाभ्यां पश्यामि, कर्णाभ्यां शृणोमि, मुखेन भाषणं करोमि, भोजनं करोमि च, उदरेण पाचनात् शक्तिं प्राप्नोमि, पादाभ्यां च चलामि, अतः भवन्तः सर्वेपि श्रेष्ठाः। भवन्तः सर्वेपि मम प्रियाः। रिपीट। पृष्ठसङ्ख्या 150-100। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। स्वप्ने स्वप्नसमये स्वप्न में इन ड्रीम रिक्तस्थानं स्वशरीरस्य निजकायस्य अपने शरीर के ऑफ हिज ओन बॉडी रिक्तस्थानम् अंगानि अवयवाः अंग बॉडी पार्ट्स रिक्तस्थानम् दृष्टवान् अपश्यत् देखा सौ रिक्तस्थानम् चर्चाम् आलापं चर्चा को डिस्कशन रिक्तस्थानम् श्रेष्ठः उत्तमः श्रेष्ठ
ग्रेट। रिक्तस्थानम अनुक्षणम, सत्वरम, उसी समय, इंस्टेंटली। रिक्तस्थानम गृहे कार्यम, गृहे पठनकर्म, गृह कार्य, होमवर्क। रिक्तस्थानम माम विना, माम विहाय, मेरे बिना, विदाउट मी। रिक्तस्थानम स्मितम मंदहासः, थोड़ा हंस के, स्माइल। रिक्तस्थानम शक्नोति, समर्थः भवति, समर्थ होता है, एबल टू। रिक्तस्थानम मार्गे, वर्तमनि, मार्ग में, ऑन रोड। रिक्तस्थानम संगीतम, सुंदरम गीतम, संगीत, म्यूजिक। रिक्तस्थानम सहाय्येन, सहाय कारणेन, सहायता से, विद हेल्प। रिक्तस्थानम प्राप्नोति, प्राप्तम करोति, प्राप्त करता है, गेट्स। रिक्तस्थानम सबलाः, बलवन्तः, बलवान, स्ट्रॉन्ग। रिक्तस्थानम भवेत्, स्यात्, हो सकता है, अथवा सकती है, मे बी, हैपन्ड। रिक्तस्थानम कोलाहलम, आरवः, शोर, क्वेरल। रिक्तस्थानम विचारयति, चिंतयति, विचार करता है, थिंक्स। रिक्तस्थानम बोधयति, ज्ञापयति, समझाता है, एडवाइसेस। रिक्तस्थानम उपकारकाणि, सहायकानि, सहायता करने वाले, हेल्पफुल। रिक्तस्थानम शक्तिम, सामर्थ्यम, ताकत, स्ट्रेंथ। रिक्तस्थानम पृष्ठ संख्या 250 वयम अभ्यासं कुर्मः। प्रश्न संख्या 1, चित्रं दृष्ट्वा अंगस्य नाम लिखन्तु। क नेत्रस्य चित्रं। रिक्तस्थानं ख उदरस्य चित्रं। रिक्तस्थानं ग पादस्य चित्रं। रिक्तस्थानं घ हृदयस्य चित्रं। रिक्तस्थानं ङ मस्तिष्कस्य चित्रम्। सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्न संख्या 2, कोष्ठकात् समुचितं क्रियापदं चित्वा उदाहरणानुसारम् अङ्गस्य कार्यं लिखन्तु। यथा नयनं, रिक्तस्थानं पश्यति, नयनं पश्यति। क मुखं, रिक्तस्थानं कोष्ठकं चलति अथवा हसति अथवा वदति। ख पादः, रिक्तस्थानं कोष्ठकं लिखति अथवा चलति अथवा पश्यति। ग कर्णः, रिक्तस्थानं कोष्ठकं हसति अथवा वदति अथवा शृणोति। घ नासिका, रिक्तस्थानं कोष्ठकम् आघ्राणं करोति अथवा नृत्यति अथवा धावति। ङ जिह्वा, रिक्तस्थानं कोष्ठकं धावनं करोति अथवा आस्वादनं करोति अथवा पश्यति। कोष्ठकेषु आगतपदेषु एकं चित्वा रिक्तस्थानानि पूरयन्तु। प्रश्न संख्या 3, कोष्ठकात् समुचितां संख्यां चित्वा रिक्तस्थानं पूरयन्तु। क मम, रिक्तस्थानं शिरः अस्ति। कोष्ठकम् एकम् अथवा अनेकम् अथवा चत्वारि। ख मम, रिक्तस्थानं पादौ स्तः। कोष्ठकं त्रयः अथवा द्वौ अथवा पञ्च। ग मम, रिक्तस्थानं केशाः सन्ति। कोष्ठकं 10 अथवा 8
अथवा बहवः। घ मम रिक्तस्थानं दन्ताः सन्ति। कोष्ठकं चत्वारः अथवा 28 अथवा 32। ङ मम हस्तयोः रिक्तस्थानं अङ्गुल्यः सन्ति। कोष्ठकं 8 अथवा 10 अथवा 15। अत्र एकं चित्वा रिक्तस्थानेषु पूरयन्तु। प्रश्नसङ्ख्या 4। 53% कोष्ठकात् समुचितं क्रियापदं चित्वा उदाहरणानुसारं शरीराङ्गस्य नाम लिखन्तु। यथा पश्यति रिक्तस्थानम् उदाहरणं नयनं, पश्यति नयनं। क शृणोति रिक्तस्थानं कोष्ठकं गुल्फः अथवा चिबुकम् अथवा कर्णः। ख धावति रिक्तस्थानं कोष्ठकं पादद्वयम् अथवा हस्तद्वयम् अथवा नयनद्वयम्। ग नमति रिक्तस्थानं कोष्ठकं शिरः अथवा कूर्परः अथवा जङ्घा। घ सूचयति रिक्तस्थानं अङ्गुली, नखः अथवा चरणः। ङ लिखति रिक्तस्थानं कोष्ठकं हस्तः अथवा मणिबन्धः अथवा कटिः। रिपीट एकं चित्वा रिक्तस्थानं पूरयन्तु। प्रश्नसङ्ख्या 5। पट्टिकातः शब्दान् चित्वा यथायोग्यं गुणेषु लिखन्तु। पट्टिका नासिका, मणिबन्धः, चिबुकं, कूर्परः, हस्तः, मणिबन्धः, कपोलः, भुजः, ललाटं, स्कन्दः, जङ्घा, नयनं, जानु, उरुः। अग्रे बालिकायाः मुखस्य चित्रमस्ति। रिक्तस्थानानि सन्ति 1 2 3 4 5 6 7। अग्रे स्कन्धस्य, बाहोः, अङ्गुलीनां च चित्रमस्ति। रिक्तस्थानानि सन्ति 1 2 3 4 5 6 7। जङ्घा अस्ति, पादः अस्ति, अङ्गुल्यश्च सन्ति। रिक्तस्थानमस्ति 1 2 3 4 5 6 7। चित्राणां विषये रिक्तस्थानेषु लिखन्तु। पृष्ठसङ्ख्या 54-100। प्रश्नसङ्ख्या 6। कोष्ठकात् समुचितं पदं चित्वा वाक्यानि रचयन्तु। क अहं रिक्तस्थानं गायनं करोमि। कोष्ठकं पादेन अथवा नासिकया अथवा मुखेन। ख अहं रिक्तस्थानं धावनं करोमि। कोष्ठकं पादाभ्याम् अथवा ललाटेन अथवा कर्पूरेण। ग अहं रिक्तस्थानम् आघ्राणं करोमि। कोष्ठकं नखैः अथवा नासिकया अथवा चरणेन। घ अहं रिक्तस्थानं श्रवणं करोमि। कोष्ठकं कर्णाभ्याम् अथवा नासिकया अथवा अङ्गुष्ठैः। ङ अहं रिक्तस्थानं भोजनं करोमि। कोष्ठकं मुखेन अथवा पादेन अथवा नासिकया। रिक्तस्थानेषु एकं पदं चित्वा लिखन्तु। प्रश्नसङ्ख्या 7। पट्टिकातः समुचितं शरीराङ्गं चित्वा भगिनी कुत्र किं धरति इति सूचयन्तु। पट्टिका कण्ठे, ललाटे, नयनयोः, ओष्ठयोः, पादयोः, कर्णयोः, हस्तयोः, वामहस्ते, अङ्गुल्यां, नेत्रयोः।
भगिनी रिक्तस्थानं पादुकाद्वयं धरति। भगिनी रिक्तस्थानं मुद्रिकां धरति। भगिनी रिक्तस्थानं मालां धरति। भगिनी रिक्तस्थानम् उपनेत्रं धरति। भगिनी रिक्तस्थानम् ओष्ठरागं धरति। भगिनी रिक्तस्थानं कङ्कणानि धरति। भगिनी रिक्तस्थानं घटीयन्त्रं धरति। भगिनी रिक्तस्थानं कुण्डलद्वयं धरति। भगिनी रिक्तस्थानं कुङ्कुमं धरति। भगिनी रिक्तस्थानं कज्जलं धरति। रिक्तस्थानेषु पट्टिकातः चित्वा एकमेकं पदं लिखन्तु। प्रश्नसङ्ख्या 8। वाक्यं शुद्धम् अशुद्धं वा इति सूचयन्तु। क. अहं कर्णाभ्यां भोजनं करोमि। कोष्ठकं शुद्धम् अथवा अशुद्धं। ख. अहं नासिकाद्वारा श्वासं स्वीकरोमि। कोष्ठकं शुद्धम् अथवा अशुद्धं। ग. अहम् अङ्गुष्ठैः गणनां करोमि। कोष्ठकं शुद्धम् अथवा अशुद्धं। घ. अहं नयनाभ्यां श्रवणं करोमि। कोष्ठकं शुद्धम् अथवा अशुद्धं। ङ. अहं हस्तेन कार्यं करोमि। कोष्ठकं शुद्धम् अथवा अशुद्धं। पृष्ठसङ्ख्या 55-100 योग्यताविस्तरः। अस्मिन् पृष्ठे एकं चित्रमस्ति। बालकः अस्ति चित्रे। बालकस्य दक्षिणभागे वामभागे च शरीराङ्गानां नामानि लिखितानि सन्ति। केशाः, बाल, नेत्रम्, आँख, कर्णः, कान, मुखं, मुख, कण्ठः, गला, भुजः, बाजू, वक्षस्थलं, छाती, उदरं, पेट, अंगुल्यः, उंगलियां, कटिः, कमर, उरुः, जांघ, जानू, घुटना, पादः, पैर, अंगुल्यः, अंगुलियां, पार्ष्णिः, एड़ी, पादांगुष्ठः, पैर का अंगूठा, नखाः, नाखून, गुल्फः, टखना, जंघा, जांघ, ललाटम, माथा, भ्रूः, भौं, नासिका, नाक, कपोलः, गाल, चिबुकम, ठोड़ी, ग्रीवा, गर्दन, स्कंदः, कंधा, स्तनः, स्तन, कफोणिः अथवा कूर्परः, कोहनी, नाभिः, नाभि, मणिबन्धः, कलाई, अंगुष्ठः, अंगूठा, हस्तः, हाथ। पृष्ठसङ्ख्या 56-100 मधुराष्टकं पठन्तु स्मरन्तु च। पृष्ठसङ्ख्या 56-100 मधुराष्टकं पठन्तु स्मरन्तु च। चित्रे द्वौ बालकौ चित्रपटं गृहीत्वा स्थितौ स्तः। अत्र मधुराष्टकं गीतं लिखितमस्ति। मधुराष्टकम्। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरम् अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं
मधुराधिपतेरखिलं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपतेरखिलं मधुरम् वेणुर्मधुरो रेणुर्मधुरः पाणिर्मधुरः पादौ मधुरौ नृत्यं मधुरं सख्यं मधुरं मधुराधिपतेरखिलं मधुरम् गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं रूपं मधुरं तिलकं मधुरं मधुराधिपतेरखिलं मधुरम् कर्णं मधुरं तरणं मधुरं हरणं मधुरं रमणं मधुरं वमितं मधुरं शमितं मधुरं मधुराधिपतेरखिलं मधुरं गुञ्जा मधुरा माला मधुरा यमुना मधुरा वीची मधुरा सलिलं मधुरं कमलं मधुरं मधुराधिपतेरखिलं मधुरम् गोपी मधुरा लीला मधुरा युक्तं मधुरं मुक्तं मधुरं दृष्टं मधुरं सृष्टं मधुरं मधुराधिपतेरखिलं मधुरम् गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा दलितं मधुरं फलितं मधुरं मधुराधिपतेरखिलं मधुरम् अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरम् इति मधुराष्टकं श्रीवल्लभाचार्यकृतं। गतिविधिकार्यं कक्षायां सर्वे छात्राः शिक्षकस्य मार्गदर्शनेन अस्य पाठस्य नाट्याभिनयं कुर्वन्तु। परियोजनाकार्यं योग्यताविस्तरभागे विद्यमानं चित्रं स्फोरकपत्रे रचयित्वा अङ्गानां नामानि लिखन्तु। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकं। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मंजुकुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।